गाँ शेष मुंडे तू बसी अछु ना तोर ग्राम देवती विपदे आपदे घंट घोड़ाई रखु सदा सुखे रही थांती तते आश्रा करी तो ग्रामवासी। आपण माने देखुछंती विलेज विजन टीवी मो गाँ का भारी सुंदर। ओम श्री दुर्गा देवी नमः। अथ तंत्रोक्तं देवी सूक्तं। नमो देवी महादेवी शिवाय सततं नमः। नमः प्रकृते भद्राय नियताः प्रणताः स्मताम्। रौद्राय नमो नित्याय गौर्जे धात्रे नमो नमः। ज्योत्स्नाय चेन्दुरूपिणे सुखाय सततं नमः। कल्याणे प्रणतां वृद्धे सिद्धे कुर्मो नमो नमः। नैऋत्ये भूभृत्वां लक्ष्मी सर्वाणे ते नमो नमः। दुर्गाय दुर्गपाराय साराय सर्वकारिणे ख्याते तथैव कृष्णाय धूम्राय सततं नमः। अतिसौम्यातिरौद्राय नतास्तस्यै नमो नमः। नमो जगत्प्रतिष्ठाय देव्यै कृत्यै नमो नमः। सर्वभूतेषु विष्णुमायेति सद्धिता। नमोस्तस्यै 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 नमो नमः। नमोस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतनेत्यभिधीयते। नमोस्तस्यै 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 नमो नमः। नमोस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता। नमोस्तस्यै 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 नमो नमः। नमोस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता। नमोस्तस्यै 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 नमो नमः। नमोस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु युधारूपेण संस्थिता। नमोस्तस्यै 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 नमो नमः। नमोस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता। नमोस्तस्यै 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 नमो नमः। नमोस्तस्यै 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 नमो नमः।
नमोस्तस्यै नमो नमः नमोस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कृष्णरूपेण संस्थिता नमोस्तस्यै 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 नमो नमः नमोस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमोस्तस्यै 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 नमो नमः नमोस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमोस्तस्यै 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 नमो नमः नमोस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमोस्तस्यै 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 नमो नमः नमोस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमोस्तस्यै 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 नमो नमः नमोस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमोस्तस्यै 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 नमो नमः नमोस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमोस्तस्यै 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 नमो नमः नमोस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमोस्तस्यै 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 नमो नमः नमोस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमोस्तस्यै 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 नमो नमः नमोस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमोस्तस्यै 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 नमो नमः नमोस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमोस्तस्यै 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 नमो नमः नमोस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता
नमोस्तस्यै नमोस्तस्यै नमो नमः नमोस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमोस्तस्यै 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 नमो नमः नमोस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु जा भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः चितिरूपेण जागृच्छ्नमेतत् व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः स्तुतासुरैः पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दीनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः चा सम्प्रन्तं चौधत दैत्यतापितैः रस्माभिरिषा च सूरे नमस्यते चा च स्मृत्वा तत्क्षणमेव हन्ति न सर्वापदो भक्तिविनम्रमूर्तिभिः। धन्यवाद। ଏହି ଭିଡିଓଟି ଦେଖି ଲାଇକ୍ ସେୟାର କମେଣ୍ଟ କରିଥିବାରୁ। आपने विलेज विजन टीवी मो गाँ सबुठ सुंदर गाँ का भारी सुंदर